श्रीगणेश प्रातः स्मरणं प्रातः स्मरामि गणनाथ मनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड आखण्डलादिसुरनायक बृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलङ्घनविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथ मनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड आखण्डलादिसुरनायक बृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलङ्घनविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथ मनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड आखण्डलादिसुरनायक बृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलङ्घनविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथ मनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड आखण्डलादिसुरनायक बृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलङ्घनविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथ मनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्ड आखण्डलादिसुरनायक बृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलङ्घनविभुं वरकुञ्जरास्यम्
अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायक वृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायक वृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायक वृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायक वृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम् उद्दण्ड विघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायक वृन्दवन्द्यम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य प्रातः स्मरामि गणनाथमनाथ बन्धु सिन्दूरपूरपरिशोभितदण्डयुग्मम्
उद्दंड विघ्न परिखंडन चंडदंड आखंडरादिसुरनायक बृंदवंदयम् प्रातर्नमामि चतुरानन वन्द्यमानम् इच्छानुकूलमखिलं च वरं ददानम् तन्तुन्दिलं द्विरसनाधिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयो शिवाय प्रातर्भजाम्यभयदं खलु भक्तशोकदावानलङ्घनविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशनहव्यवाहम् उत्साहवर्धनमहं सुतमीश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् श्री गणेश प्रातः स्मरण स्तोत्रम्।